इक्ष्वाकुकुलनाथस्य स्नुषां दशरथश्चय अवाच्यं वदतो जिह्वा कथं न पतिता तव किं स्मृतिर्वीर्यं दवा नार्ययो मां भर्तुरसन्निधौ अपकृत् यागतः पापदेना दृष्टो महात्मना न त्वं रामस्य सदृशो दास्येभ्यस्य न युज्यसे अजेयसत्यवादी च रणश्लाघी च राघवः जानक्या वरुषं वाक्यमेव मुक्तो दशानन ज्वालतः कोपा चिदास्त इव भावकः विवृत्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणं मैथिलीं हन्तुमारब्ध कृतं दता स्त्रीणां मद्यात् समुद्भत्य तस्या भार्या दुरात्मन वरामन्दोदरी नाम तया सा प्रतिशेषितः उक्तश्च मधुरां वाणीं तया सा मदनार्दितः सीतया तव किं कार्यं महेन्द्र समविक्रमदेव गन्धर्वकन्याभिर्यक्षकन्याभिरेव च सार्धं प्रभो रामस्वेह सीतया किं करिष्यसि ततस्ताभिः समेदाभिर्नारिभिः सममहाबल प्रसाद्य सहसा दीदो भवनं स्वं निशाचर यादेतस्मिन् दशग्रीव राक्षस्यो विकृतानना सीतां निर्भर्तस्यामासुर्वाग्यै क्रूरैः सुदारुणैः दृढवद्भाषितं दासां गणय्यामास जानकी।